प्रिय भक्तों, आज हम आपको मंगल करता विघ्नहर्ता श्री गणेश जी महाराज के एक ऐसे दिव्य मंत्र को सुनाने जा रहे हैं, जिसका अगर आप नियमित 108 बार जाप या सिर्फ श्रवण ही कर लेते हैं तो आपके सभी कार्यों में सफलता निश्चित है। श्री गणेश जी महाराज के इस दिव्य मंत्र के श्रवण से बड़ी मुसीबत भी दूर हो जाती है। लोगों का कर्ज भी कुछ ही महीने में समाप्त हो जाता है और व्यापार और व्यवसाय में वृद्धि होने लगती है और मोटा मुनाफा कमा पाते हैं। यदि आपके जीवन में भी ढेर सारी परेशानियां हैं और आप उन परेशानियों से छुटकारा पाना चाहते हैं तो आपके लिए भगवान गणेश का यह मंत्र इतना चमत्कारी है कि इसके नियमित 108 बार जाप या सच्चे मन से श्रवण से ही जीवन में आने वाली सभी बाधाएं और परेशानियां दूर हो जाती है और उनके प्रिय भक्तों की सभी मनोकामनाएं बहुत ही जल्द पूरी हो जाती है। इसलिए जो मंत्र हम आपको बताने जा रहे हैं उसका श्रवण 108 बार करना है। तो आइए भक्तों, विघ्नहर्ता श्री गणेश के इस महामंत्र का श्रवण कर लेते हैं। उसके लिए बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फोन पर चला देना है और ध्यान रहे इस मंत्र को पूरा 108 बार श्रवण करें। अगर इससे भी ज्यादा कर सके तो दोबारा इस वीडियो को चला ले। वीडियो पसंद आए तो वीडियो को लाइक अवश्य करें और हमारे चैनल को सब्सक्राइब भी जरूर करें और कमेंट में विघ्नहर्ता गणेश की जय लिखना ना भूलें। और मंत्र इस प्रकार है। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीम यायाखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि। नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि। नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयायाखिलबुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्। त्रयीमयाय बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्यबुद्धि नित्यं निरिहाय नमोऽस्तु नित्यम्।